सबलित पद्मरुचिं सुरपति वन्द्यं सुन्दरनृत्यं सुरचित मणिमकुटम् प्रणमत देवं प्रकटित तालं षड्गिरितालमिदं तत्तत् षड्गिरितालमिदं तत्तत् षड्गिरितालमिदं लम्बोदरवर कुञ्जासुरकृत कुङ्कुमवर्णधरम् श्वेतसशृङ्गं मोदकहस्रं प्रीतिसफलसफलम् नयनत्रयवर नागविभूषित नानागणपतिदं तत्तद्नयनत्रयवर नागविभूषित नानागणपतिदं तत्तद्नानागणपतिदं तत्तद्नानागणपतिदं धवलित जलधर धवलित चन्द्रं फणिमणिकिरण विभूषित खड्गम् तनु तनु विषहर शूलकपालं हर हर शिव शिव गणपतिमभयम् कटतट विगलित मद जल जलदित गणपति वाद्यमिदं कटतट विगलित मद जल जलदित गणपति वाद्यमिदं तत्तद् गणपति वाद्यमिदं तत्तद् गणपति वाद्यमिदं तत्तदिन्नं तरिकु तरि जन कुकुतद्दि कुकुतगिट डिंग डिंग गुडि गुण कुकुतद्दि तत्त झम झम तरिता तझम झम तरिता तकत झम झम तरिता तझम झम तरिता तरिता धन जनु तजनु दिमिता किडनर्दोम तकिट किडनर्दोम तकिट किडनर्दोम ताम तकत किट तत्तोम शशिकलित मौलिनं शूलिनं तकत किट तत्तोम विमल शुभ कमल जल पादुकं पानिनं दित्त किट तत्तोम प्रणवद गण गुण कलित शोभनं शोभितम् दित्त किट तत्तोम मृदुल भुज सरसिल विशानकं पोषणम् तकत किट तत्तोम फणस फल कगल फल मोदनं मोदकम् तकत किट तत्तोम प्रणत गुरु शिवतनय गणपति तालनं गणपति तालनं गणपति तालनं ओम दाता पुरस्ताद्य मुदा जहारा शक्रः प्रविद्वान् प्रविशस्यतस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यः पन्था अयनाय विद्यते ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमानित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्याग्नेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणः परो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्मतत्त्वं नारायणः परः नारायणः परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्
निर्योद्वा व्यवस्थिता नीलतो यतमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीताभा स्वक्त्यनुपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थिता स ब्रह्मस्य शिवस्य सेन्द्रसोऽक्षर परमस्वराट् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै
विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो ईशानां सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिं ब्रह्मणोऽधिपतिं ब्रह्म शिवो मे अस्तु सदाशिवो तद्विष्णो यत्परमं पदगुं सदा पश्यन्ति सूर्ययः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवांसः समिन्दते विष्णो यत्परमं पदं मृतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ वज्रनखाय विद्महे तीक्ष्णदंष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ॐ वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगुं हरतु मे पापं दूर्वातु स्वप्ननाशिनी काण्डात् परो हन्ति परुषः परि एवानो दूर्वे प्रतनु सहस्रेण शतेन च या शतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्ते देवीस्तके विदेमः हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे आकाशात् पतितं तोयम् यदा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति शतं जीव शरदो
शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः